शिवे सर्वार्थसाधिके ଶରଣ୍ୟେ ତ୍ରୟମ୍ବକେ ଗୌରୀ ନାରାୟଣୀ ନମସ୍ତୁତେ। ଏ ମନୁଷ୍ୟ ଜୀବନ ଅତୀବ ଦୁର୍ଲଭ। ଏ ଜୀବନରେ ବିଭୁ କୃପା ଲାଭ କରିବା ପାଇଁ, ସକଳ ଦୁଃଖ ବିନାଶ କରିବା ପାଇଁ, ସକଳ ମନସ୍କାମନା ପୂର୍ଣ୍ଣ କରିବା ପାଇଁ ଶ୍ରୀକୃଷ୍ଣ ବିରଚିତ ଦୁର୍ଗା ସ୍ତୋତ୍ର ଆସନ୍ତୁ ଶ୍ରବଣ କରିବା। ଓମ୍ ତ୍ୱମେବ ସର୍ବଜନନୀ ମୂଳ ପ୍ରକୃତିରୀଶ୍ୱରୀ ତ୍ୱମେବାଦ୍ୟା ସୃଷ୍ଟିବିଧौ ସ୍ୱେଚ୍ଛୟା ତ୍ରିଗୁଣାତ୍ମିକା କାର୍ଯ୍ୟାର୍ଥେ ସଗୁଣା ତ୍ୱଞ୍ଚ ବସ୍ତୁतो ନିର୍ଗୁଣା ସ୍ୱୟଂ ପରಂ ବ୍ରହ୍ମା ସ୍ୱରୂପା ତ୍ୱं ସତ୍ୟା ନିତ୍ୟା ସନାତନୀ। ତେଜଃ ସ୍ୱରୂପ ପରମା ଭକ୍ତାନୁଗ୍ରହ ବିଗ୍ରହା ସର୍ବସ୍ୱରୂପା ସର୍ବେଶା ସର୍ବାଧାରା ପରାତ୍ପରା ସର୍ବବୀଜ ସ୍ୱରୂପା ଚ ସର୍ବପୂଜ୍ୟା ନିରାଶ୍ରୟಂ ସର୍ବଜ୍ଞା ସର୍ବତୋ ଭଦ୍ରା ସର୍ବମଙ୍ଗଳ ମଙ୍ଗଳା। ସର୍ବବୁଦ୍ଧି ସ୍ୱରୂପା ଚ ସର୍ବଶକ୍ତି ସ୍ୱରୂପିଣୀ ସର୍ବଜ୍ଞାନ ପ୍ରଦା ଦେବୀ ସର୍ବଜ୍ଞା ସର୍ବଭାବିନୀ। ତ୍ୱं स्वाहा देवदाने च पितृदाने स्वधा स्वयं दक्षिणा सर्वदाने च सर्वशक्तिस्वरूपिणी। निद्रा त्वं च दया त्वं च तृष्णा त्वं च मनप्रिया क्षुत्कान्ति शान्तिरिषा च कान्तिसृष्टि च शाश्वती। सदा पृष्टि च तन्द्रा च लज्जा शोभादया तथा सतां सम्पदस्वरूपा श्रीर्विपतिरसतामिहं। प्रीतिरूपा पुण्यवतां पापिनां कलहाङ्कुरा शाश्वत कर्ममयी शक्तिः सर्वदा सर्वजीविनां। देवेभ्यो स्वपददात्री धातृधात्री कृपामयी हिताय सर्वदेवानां सर्वासुरविनाशिनी। जोगनिद्रा जोगरूपा जोगदात्री च जोगिनां सिद्धिस्वरूपा सिद्धानां सिद्धिदाता सिद्धिजोगिनी। महेश्वरी च ब्रह्माणि विष्णुर्माया च वैष्णवी भद्रदा भद्रकाली च सर्वलोकभयङ्करी। ग्रामे ग्रामे ग्रामदेवी गृहदेवी गृहे गृहे सतां कीर्तिः प्रतिष्ठा च निन्दा त्वं सदा सदा। महायुद्धे महामारी दुष्टसंहारकारिणी रक्षास्वरूपा शिष्टानां मातेव हितकारिणी। बन्ध्या पूजा स्तुता त्वं च ब्रह्मादीनां च सर्वदा ब्राह्मण्यरूपा विप्राणां तपस्या च तपस्विनां। विद्या विद्यावता त्वं च बुद्धिर्बुद्धिमतामसतां मेधाश्रुतिस्वरूपा च प्रतिभा प्रतिभावतां राजा प्रतापरूपा च विशां वाणिज्यरूपिणीं। सृष्टौ सृष्टिस्वरूपा त्वं रक्षारूपा च पालने। तथान्ते त्वं महामारी विश्वस्य विश्वपूजिते कालरात्रि महारात्रि मोहारात्रिश्च मोहिनी। रत्तयामेतमाया त्वं जया सम्मोहिता जगत् जया मुग्धो हि विद्वांश्च मोक्षमार्ग न पश्यति। इत्यात्मना कृतं स्तोत्र दुर्गाया दुर्गनाशनं पूजाकाले पठेद्यो हि सिद्धिर्भवति वाञ्छता। बन्ध्या च काकबन्ध्या च मृतवश्चा च दुर्भगा श्रुत्वा स्तोत्रवर्षमेकं सुपुत्र लभते ध्रुवम्। कारागारे महाघोरे जो बद्धो दृढबन्धने श्रुत्वा स्तोत्रमासमेकं बन्धनामुच्यते ध्रुवम्। जख्मग्रस्तो गलकृष्टि महाशूली महाज्वरे श्रुत्वा स्तोत्रवर्षमेकं सद्यो रोगात् प्रमुच्यते। पुत्रभेदे प्रजाभेदे पत्नीभेदे च दुर्गतः श्रुत्वा स्तोत्रमासमेकं लभते नात्र संशयः। राजद्वारे श्मशाने च महारण्ये महास्थले हिंस्रजन्तु समीपे च श्रुत्वा स्तोत्र प्रमुच्यते। गृहदाहे चदावग्ने दस्युसैन्यसमन्विते स्तोत्रश्रवणमात्रेण लभते नात्र संशयः। महादरिद्रमूर्खश्च वर्षस्तोत्र पठेतुजः विद्यावान् धनवानश्चैव स भवते नात्र संशयः। इति श्रीकृष्णकृत दुर्गास्तोत्र सम्पूर्णम्।